दुर्गा सप्तशती के संपुट मंत्रों द्वारा फल प्राप्ति के साधन। दुख दारिद्र्य निवारणार्थ। दुर्गे स्मृता हरिशिवी तमशेष जन्तोः स्वस्थै स्मृता मतिमतीव शुभां ददासि। दारिद्र्यदुःखभयहारणिका तु धन्या सर्वोपकारकरणाय सदात्र चित्ता। विविध उपद्रवों के शमनार्थ। रक्षांसि यत्रोग्रविशासनागा यत्रारयोदस्युबलानि यत्र दावानलो यत्र तदाब्धिमध्ये तत्र स्थिता त्वं परिपासि विश्वं। विपत्ति नाशक तथा शुभदायक। करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः। विश्वव्यापी विपत्ति नाशक। देवी प्रपन्नार्तिहरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य। आपत्ति उद्धारक। शरणागत दीनार्त परित्राणा परायणे सर्वशातिर्हरे देवी नारायणी नमस्तुते। विश्व संबंधी अभ्युत्थान। विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिका धारयसीति विश्वं विश्वेश वन्द्या भवती भवन्ति विश्वाश्रया ये त्वयि भक्तिनम्रः। सामूहिक कल्याणार्थ। दिव्यायया तदमिदं जगदात्मशक्त्या निःशेष देवगणशक्तिसमूहमूर्त्या तामम्बिकामखिलदेवमहर्षिपूज्यां भक्ता नतः स्म विदधातु शुभानिशानः। पापनाशक। हिनस्ति दैत्यतेजांसि स्वनेना पूरया जगत् सा घंटा पातु नो देवी पापेभ्यो नः सुतानिव। भय निवारक। सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यो त्राहि नो देवी दुर्गे देवी नमस्तुते। रोगनाशक। रोगान् शेषान् पहंसि तुष्टारुष्टा तु कामान् सकलान् भीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितायाश्रयतां प्रयान्ति। अपमृत्यु विनाशार्थ। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्यमामृतात्। स्वरक्षणार्थ। शूलेन पायनो देवी पाय खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापजानिः स्वनेन च। महामारी नाशक। जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमस्तुते। सर्वबाधा प्रशमनार्थ। सर्वबाधा प्रशमनन्त त्रैलोक्यशिखिलेश्वरी एवमेव त्वया कार्यमस्मद्वैरिविनाशनम्। सर्वकल्याणार्थ। सर्वमंगलमांगल्ये शिवे सर्वार्थिसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमस्तुते। सौभाग्य और आरोग्य कारक। ते सौभाग्यमारोग्यं देहि मे परं मम सुखं रूपं देहि जयं देहि यशो देहि दुसो जयि। सर्वांगीण अभ्युत्थान। तेषां मता जनपदेषु धनानि तेषां तेषां यशांसि न च सीदति धर्मवर्गः। धन्यास्त एव। निर्भृतात्मजभृत्यधारा येषा येषां सदा विदयदा भवति प्रसन्ना। सुलक्षणा पत्नी की उपलब्धि में पत्नीं मनोरमां देहि मनोमृतानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवा। इच्छित पति प्राप्ति के लिए ओम कात्यायनी महामाये महायोगिन्यधीश्वरी नंद गोपसुते देवी पति में कुरुते नमः। समस्त कार्यों की सिद्धि के लिए शरणागत दीनार्थ परित्राण परायणे सर्वशातिर हरे देवी नारायणी नमस्तुते। विश्व रक्षणार्थ या श्रीः स्वयं सुकृतीनां भवनेष्वलक्ष्मीः पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सतां कुलजना प्रवश्य लज्जा तां तां नतः स्म परिपालय देवि विश्वं तां त्वां नतः स्म परिपालय देवि विश्वं। विश्वताप के त्राण पाने के लिए देवी प्रसीद परिपालयनूरिभीति नित्यं यथा शूरवधा ददुनैव सद्यः पापानि सर्वजगतां प्रशमं नयांसु उत्पात पाकजनिताश्च महोपसर्गान्। विश्व की अमांगलिक फल तथा भयनाशक यस्या प्रभावमतुलं भगवाननन्तो ब्रह्मा हरस्य नैव वक्तुबलं बलं च सा चण्डिकाखिल जगत् परिपालनाय नासाय चाबुभवस्य मतिं करोतु। शक्ति प्राप्ति के लिए सृष्टि स्थिति विनाशानां शक्तिभूते सनातनी गुणाश्रयी गुणमयी नारायणी नमस्तुते। धन पुत्रादि की वृद्धिकारक तथा बाधानाशक सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। प्रसन्नता की उपलब्धि के लिए प्रणतानां प्रसीदत्वं देवी विश्वार्तिहारिणी त्रिलोक्यवासिनामीति लोकानां वरदा भव। मोक्ष लाभ के लिए विदेहि देवी कल्याणं विदेहि परमां श्रियं रूपं देहि जयं देहि यशो देहि दुसोजयी। संपूर्ण विद्याओं की प्राप्ति तथा समस्त स्त्रियों में मातृभावात्मक विद्या समस्ता तव देवी भेदाः स्त्रियो समत्सा सकला जगत्सु त्वयैकया पूरितमम्बयेतत् काते स्तुति स्तव्य परापरोक्तिः। पापनाश एवं भक्ति प्राप्ति के निमित्त नतेभ्य सर्वदा भक्त्या चंडिके दुरितापहे रूपं देहि जयं देहि यशो देहि दुसोजयी यशो देहि दुसोजयी। स्वर्ग तथा मोक्ष प्राप्ति के लिए सर्वभूता यदा देवी स्वर्गमुक्तिप्रदायिनी त्वं स्तुता स्तुतैका वा भवन्तु परमुक्तयः। स्वप्न का शुभाशुभ फल दुर्गे देवी नमस्तुभ्यं सर्वकामार्थसाधिके मम सिद्धिं सिद्धिं वा स्वप्ने सर्वं प्रदर्शय। स्वराज्य प्राप्ति के लिए ततो बभ्रे नृपो राज्य बिभ्रंशयन्यजन्मनि अत्रैव च निजं राज्यं हतशत्रुं बलं बलात्। इच्छित फल की प्राप्ति के लिए एवं देव्या वरं लब्धा सुरथा क्षत्रियर्षभ बाल रोगनाशक हिनस्ति दैत्य तेजांसी स्वनेना पूरया जगत् सा घंटा पातु नो देवी पापेभ्यो नः सुतानिव। शत्रुनाशक मम वैरिं वशं यातः कानुभोगानुलप्स्यते ये ममानुगता नित्यं प्रसादधन भोजने विद्यालाभार्थः इत्युक्ता सा तदा देवी गंभीरान्तः स्मिता जगो दुर्गा भगवती भद्रा ययेदं धार्यते जगत्। संपत्ति वर्धक इत्यं निशम्य देवानां वञ्चासी मधुसूदना चकार कोपं संबुश्च भ्रिकुटी कुटिलाननो। सुख समृद्धि के लिए शब्दात्मिका सुविमर यजुषां निधान मुदगीतरम्य पदपाठवता च शाम्नां देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परमार्तिहन्त्री। राज्यवशीकरण ममाश्च च भवतेषा विवेकानन्दस्य मूढ़ता सम्मोहन ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति। मारण प्रयोग एवं मुक्ता समुत्पत्त्या सारूढ़ातं महाशुरं पादेनाक्रम्य कंठे च शूलेने मताडयत। धन वृद्धि के लिए कांसोस्मितां हिरण्यं प्रकारां माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपवे श्रियं। सकल कामना सिद्धि के लिए यम यम चिंतयते कामं तं तं प्राप्नोति निश्चितं परमैश्वर्यमतुलं प्राप्यते भूतले पुमान्। सभी भक्तों को माँ दुर्गा अष्टमी की शुभकामनाएं। और ये मंत्र जो मैंने पढ़े, अगले अध्याय में सारे मंत्र पढ़े जाएंगे, आप इनका लाभ उठाएं।